कक्षायाः आरम्भं कुर्मः मङ्गलेन। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनीयं च सूत्रकारं च प्रणयोऽस्मि मुनित्रयम्। नमस्कारः सर्वेभ्यः, स्वागतम्। अधुना अस्माकं कक्षायाः समयः किञ्चित् परिवर्तितः। नाम 6:30 8:00 भारतीय समयानुसारं कक्षायाः समयः वर्तते अधुना। तत्र नाम अर्धहोरापर्यन्तं तस्य समयः न्यूनः जातः। नाम डेलैट् सेविंग् अस्ति खलु, तेन कारणेन अधुना 6:30 8:00 अस्तु। तर्हि अधुना वयं कक्षायां के अंशाः कान् अंशान् पठितवन्तः। नाम प्रथमतः इदानीं कर्तरि प्रयोगः कर्मणि प्रयोगः। कर्मणि प्रयोगे लट्लकारः अनन्तरं लङ्लकारः। कर्तरि प्रयोग इत्युक्ते कर्तृप्रधानम् अस्ति। नाम तत्र कर्ता प्रधानं कर्तृपद प्रधानम् अस्ति। यथा कर्तृपदस्य परिवर्तनं भवति तथा तिङन्तरूपस्य परिवर्तनं भवति। नाम कर्मपदं यत्किमपि वा भवतु, कर्तरि प्रयोगे कर्तृप्रधानम् अस्ति। यथा कर्तृपदस्य परिवर्तनं भवति तथैव तिङन्तस्य परिवर्तनं भवति। यथा बालकः पाठं पठति। बालकः कर्ता अस्ति, पठति इति क्रियापदम् अस्ति। बालकौ पाठं पठतः। अत्र पाठम् इति कर्मपदम् अस्ति, तत्र तथैव तिष्ठति। परञ्च कर्ता यथा बालकौ, अधुना नाम बालकद्वयं कर्ता अस्ति, तर्हि बालकौ पाठं पठतः, तत्र तिङन्तरूपं पठतः प्रथमपुरुषे द्विवचनम् इति भवति। इति कर्तरि प्रयोगे अस्ति। कर्मणि प्रयोगे किं भवति? कर्तृवाच्य अस्ति। नाम यथा कर्मपदं परिवर्तयति, कर्मपदस्य परिवर्तनं भवति, तथैव तिङन्तरूपस्य परिवर्तनं भवति। बालकः पाठं पठति इति कर्तरि प्रयोगे अस्ति। कर्मणि प्रयोगे कथं भवति? बालकेन पाठः पठ्यते। बालकेन पाठः पठ्यते। बालकेन पाठौ पठ्येते। अत्र कर्मपदस्य परिवर्तनं भवति, अतः तिङन्तपदस्य नाम क्रियापदस्य परिवर्तनं भवति। बालकेन पाठाः पठ्यन्ते। बालकेन पाठाः पठ्यन्ते। तत्र कर्ता बालकः एव अस्ति, तत्र किमपि परिवर्तनं न भवति। परञ्च यथा कर्मपदं नाम पाठाः, पाठौ, पाठः, तत्र परिवर्तनं भवति, तथैव तिङन्तरूपस्य वा क्रियापदस्य परिवर्तनं भवति इति कर्मणि प्रयोगे। लट्लकारे क्षम्यताम्। अनन्तरं लङ्लकारस्य पाठनमपि किञ्चित् जातं गतकक्षायां। दर्शयामि एकवारं। महोदय, एकः प्रश्नः अस्ति। पृच्छतु कृपया। महाराज्ञः प्रासादम् अधितिष्ठति। कर्मणि प्रयोगे प्रासादः भवति कि अथवा प्रासादः भवति। किमर्थं भवति? पुल्लिङ्गरूपम् अस्ति खलु। परन्तु महोदय, यत्र अधितिष्ठति, अधिवसति, अभिवसति, तत्र द्वितीया एव योजनीया खलु। द्वितीया एव योजनीया, परञ्च कर्तरि प्रयोगे योजनीया। कर्मणि प्रयोगे तु तथा नाम कर्मपदं तु प्रथमा विभक्तौ एव भवति। मुख्य कर्म अस्ति खलु। महाराजः
प्रासादम् अधितिष्ठति। अधितिष्ठति। अतः महाराजेन प्रासादः प्रासादः स्थीयते। अधिष्ठीयते। अस्तु महोदय महोदय अहं गतवारं न आगतवती तो उपसर्गेण व्यवहारे पुनः एषः वर्गः मूलतः नाम पुनरावृत्ति एव अत्र भविष्यति अद्य। अतः ते सर्वे अंशाः वयं पुनः एकवारम् अद्य पठिष्यामः। धन्यवादः महोदय। महोदय अधितिष्ठति तस्य कर्मणि प्रयोग स्थीयते एव अस्ति किल? स्थीयते, तत्र अधि इति उपसर्गः अस्ति। अधिस्थीयते। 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 अधिवसति, इफ इट इज अधिवसति, प्रासादम् अधिवसति अस्ति चेत्? वसति अस्ति। वसति इति तस्य कर्मणि प्रयोगे अस्ति ऊषते। अधि तत्र किञ्चित् अधुना संध्या नाम संधि प्रक्रिया अपि तत्र भवति। अधि ऊषते इकारात् परम् उकार अधि अध्यूषते इति भवति। आदि उपसर्ग उपयोगं कर्मणि प्रयोगे भवति। प्रथमा विभक्ति नाम लट् लकारे अधिस्थीयते। अधिवसति इति उक्तवती महोदय। अधिवसति। वसति ऊषते, अधि ऊषते। पुनः तत्र इकारात् परम् उकारः अस्ति। अतः यण् संधि वयं सर्वे पठितवन्तः खलु। तत्र इकारात् परम् उकारः अस्ति तर्हि यकार आगच्छति। अध्यूषते इति भवति कर्मणि रूपम्। अवगतवती वा सरस्वती महोदय? अनन्तरं दर्शयामि अहं पुनः एकवारं। तर्हि अधुना पश्यन्तु अत्र। महोदय इतोपि प्रश्नः अस्ति। मार्गं परितं वृक्षाः सन्ति। मार्गं परितः वृक्षाः सन्ति। मार्गं परितः वृक्षैः भूयते वा भूयन्ते वा? वृक्षैः भूयते। वृक्षैः भूयते तत्र भावे रूपमस्ति खलु। अस्तु। अधुना पश्यन्तु। गृहपाठं पश्यामः वा? बहवः शङ्का अस्ति गृहपाठे। गृहपाठे कस्य गृहपाठे? वर्तमानकालस्य वा? वर्तमान। नूतनः वा प्रथमः एव? नूतनः महोदय। नूतनः। किञ्चित् शीघ्रं समापयामः यतोहि अस्माकं कक्षायाः किञ्चित् समयः। राजश्री महोदय एतत् गृहपाठं एतं गृहपाठं भवती उक्तवती नूतनं भ्राता भगिन्यैः घटिं ददाति इति वा? आं महोदय। अत्र कुत्र अस्ति संशयः कुत्र अस्ति इति वदतु। Mahodaya, I have not, I thought we will do it in detail, so I have not marked out. So I can do the doubts and ask you separately. Astu. I don't want to waste the time. कति वाक्यानि सन्ति? अस्तु 10 वा 15 निमिषाः स्वीकुर्मः। करोतु झटिति। अधुना क्रमेण गच्छामः। कः अस्ति प्रथमः? का अस्ति प्रथमा? स्वप्नः। भ्राता भगिन्यै घटीं ददाति, भ्रात्रा भगिन्यौ घटी दीयते। भ्रात्रा भगिन्यै घटी दीयते। उत्तमम्।
रूपं कथं? ओ भगिन्यै नास्ति हा आम्। भवति भगिन्यौ हा भगिनी महोदय घटिः या घटी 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 महोदय भगिन्यै महोदय वदतु। मुद्रण करोति चेत् समयः नष्टः भवति वयं एकैक I mean like वदामः क्रमान्वये वदामः and if there is a doubt we'll stop there. अस्तु ओके स्वप्ना महोदय जातः अनन्तरं द्वितीया का अस्ति कः अस्ति सरस्वती महोदय भवती वदतु माता शिशुं कथां कथयति मात्रा शिशुं कथा कथ्यते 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 अनन्तरं मात्रा शिशुः काम् इति अत्र कर्मद्वयमस्ति हा कर्मद्वयमस्ति अत्र मुख्यकर्ममस्ति कथा माता कथां कथयति हा पुनः माता शिशुं कथां कथयति अत्र मुख्यकर्मस्य एव प्रथमा भवति मात्रा शिशुं कथा कथ्यते मुख्यकर्मस्य प्रथमा भवति गौणकर्मस्य तथैव तिष्ठति नाम द्वितीया एव तिष्ठति तत्र अस्तु महोदय अग्रे त्वम् आपणं गच्छसि कस्य क्रमः अस्ति अग्रे स्वस्य नाम पुरतः स्वस्य नाम करोतु इंदिरा महोदय त्वया आपणः गम्यसे त्वया आपणः गम्यसे श्रूयते त्वया आपणः गम्यसे गम्यसे किमर्थम् अत्र गम्यसे मध्यमपुरुष रूपमस्ति कर्मपदमस्ति वा मध्यमपुरुषे अस्ति वा त्वया आपणः गम्यते त्वया आपणः गम्यते अग्रे यूयं पाठशालां गत्वा गीतानि गायत यूयं युष्माभिः पाठशालां गत्वा गीतानि गायन्ते गीयन्ते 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 उत्तमम् राममूर्ति महोदय देवदत्तः भवन्तम् उपायं सूचयति देवदत्तेन भवन्तम् उपायः सूच्यते सूच्यते उत्तमम् अग्रे मन्त्री भवतः पश्यति मन्त्रिणा भवन्तं न भवन्तः मन्त्रिणा भवन्तः दृश्यते मन्त्रिणा भवन्तः दृश्यन्ते भवन्तः दृश्यन्ते दृश्यन्ते उत्तमम् अग्रे गुरवः शिशून् जानाति गुरवः शिशून् जानाति गुरुभिः शिशुः जानाति ज्ञायते कर्मपदम् एकवचने अस्ति वा बहुवचने अस्ति शिशून् शिशून् बहुवचने तर्हि प्रथमा विभक्तौ बहुवचन शब्दं किं भवति शिशु शिशु शिशुः शिशु शिशवः
शिशवः। तर्हि अन्तिमरूपं किं सिद्ध्यति? गुरुभिः शिशवः ज्ञायन्ते। ज्ञायन्ते, उत्तमं। गुरुभिः शिशवः ज्ञायन्ते, उत्तमम्। अग्रे, विद्यार्थिनः मां स्मरन्ति। विद्यार्थिभिः अहं स्मर्ये। विद्यार्थिभिः, उत्तमम्, अहं स्मर्ये। जयन्ती महोदय, स्पष्टमस्ति वा एतत् वाक्यम्? आं महोदय। अग्रे, सर्वे त्वां प्रशंसति। कस्य क्रमः अस्ति? पुनः एकवारं क्रमस्य निर्दिष्टनं कुर्मः वा? अत्र संख्या अपि तत्र योजयतु, स्वनाम्ना पुरतः क्रमः अपि योजयतु। नमस्ते महोदय, मया क्रमसङ्ख्या न प्राप्तं। न प्राप्ता वा? भवती अहम् इदानीमेव आगच्छामि। एवम्, अस्तु। तर्हि अधुना कियत्पर्यन्तम् अस्ति? 3 4 5 6 7। लक्ष्मी महोदय, भवती 7 इति स्वीकरोतु। मधुमती महोदय एव नम्बर् न अस्ति। एकनिमिषम्। मोहना महोदय 7 अस्ति। 8 का अस्ति वा? कः अस्ति? 8 न दृश्यते। लक्ष्मी महोदय, भवती 8 स्वीकरोतु। अखिला महोदय 9 इति स्वीकरोतु। राजश्री महोदय 10 इति। महोदय मम 9। ओ, 9 अस्ति। 8 लक्ष्मी महोदय स्वीकरोतु। 11 अखिला महोदय इति स्वीकरोतु। 11 महोदय, मम संख्या 13 अस्ति। 13, अस्तु, 13 इति स्वीकरोतु यदा अस्ति चेत्। अधुना का अवशिष्टा? मधुमती इति। मधुमती भवती संख्या स्वीकरोतु। 12 इति स्वीकरोतु। 12। अधुना मम क्रमः अस्ति वा? करोतु। अधुना सर्वे त्वां प्रशंसति। सर्वैः त्वं प्रशंस्यते। सर्वैः त्वं प्रशंस्यते। एकवारम् अत्र लिख। प्रशंस्यसे। त्वं वर्तते। त्वं प्रशंस्यसे। प्रशस्यसे। प्रशंस्यसे। प्रशंस्यसे। त्वं प्रशंसे। प्रशंस्यते, प्रशंसे। प्रथम एकवचने किं भवति? प्रशंस्यते, प्रशंस्यते, प्रशंस्यन्ते, प्रशंसे, प्रशंसेथे, प्रशंस्यभ्ये, प्रशंस्ये उत्तमः पुरुषः खलु? प्रशंस्यसे। लोट्लकारे अस्ति महोदय। प्रशंस्यसे। प्रशंस्यसे, क्षम्यतां। यस्। त्वं प्रशंस्यसे। अग्रे करोतु। पितरः अस्मान् बोधयति। पितरः अस्मान् बोधयति। पितृभिः वयं बोध्यामहे। पितृभिः वयं बोध्यामहे। उत्तमम्। अग्रे शुनकः आवां स्पृशति। शुनकेन आवां स्पृश्यावहे। स्पृश्यावहे, उत्तमम्। अग्रे कस्य क्रमः अस्ति? कर्मकरः युवां वन्दते। कर्मकरेण युवाभ्यां वन्देते। वन्द्येते, उत्तमम्। युवाभ्यां कथं महोदय? युवां खलु?
कर्मकरेण युवां क्षम्यतां कर्मकरेण युवां वन्देते युवां किं भवति वन्देत् वन्देते वन्द्येते वन्देते युवां वन्देते भवान् युवाभ्यां न भवति वा? युवाभ्यां न भवति महोदय। अत्र अधुना कर्ता कर्मकरः अस्ति तस्य तृतीया भवति, कर्मपदं युवाम् अस्ति तस्य प्रथमा भवति। प्रथमा विभक्तौ युष्मत् शब्दस्य द्विवचने किं भवति? युवामेव भवति खलु। कर्मकरेण युवां किं भवति? वन्देते युवां वन्देते। अस्तु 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 महोदय। अवगतं वा? आं महोदय। युवां तत्र कर्मपदं वन्देते वदतु। वन्देते इत्युक्ते किम्? अस्तु अस्तु महोदय। I thought it's a small यदा युवां कर्मकरं वन्देते इति भवति किं भवति? अत्र युवाभ्यां कर्मकरः वन्दते वन्दते वन्द्यते। अवगतं वा? महोदय, नवम प्रश्न उत्तरं प्रशस्यसे नाट् प्रशंस्यसे। मकार नास्ति तत्र। अत्र मकार प्रशस्यसे भवति। शंसति प्र इस् द उपसर्ग। तत्र नकारस्य लोपः भवति। आमां सत्यं, नकारस्य लोपः भवति। क्षम्यतां, तत्र इति एव योग्यमस्ति। प्रशस्यसे प्रशस्यसे। धन्यवादः। युवाभ्यां किमर्थं लोपः भवति? तत्र एकं सूत्रमस्ति। यथा अहम् एकनिमिषं, कुत्र अस्ति? यथा मन्नाति तत्र मन्थ्यते। किमर्थं लोपः भवति इत्युक्ते तत्र सूत्रमस्ति महोदय। तस्य मकारस्य लोपः भवति। तत्र यदा नाम सूत्रं तु अहं न जानामि, परञ्च तत्र लोपः तु भवति एव। तत्र बहवः उदाहरणानि सन्ति, बहूनि उदाहरणानि सन्ति यत्र लोपः भवति। अस्तु, धन्यवादः। दुष्टाः भवति पीडयति। दुष्टैः भवत्यः पीड्यते। भवत्यः पीड्यते भवति वा पीड्यन्ते भवति? पीड्यन्ते। दुष्टैः भवत्यः पीड्यन्ते। अग्रे महोदय, पीड्यन्ति वा पीड्यन्ति? पीड्यते एकनिमिषम्। अत्र किं भवति? पीडयते इति भवति खलु। पीडयन्ते। शिवकामि महोदय, अत्र पीडयन्ते इति भवति। अस्तु महोदय। दुष्टैः भवत्यः पीडयन्ते। पीड्यन्ते पीड्यन्ते वा पीडयन्ते वा महोदय? यत्र कुत्रापि अत्र निजन्तः नाम
निच् अत्र पीडयन्ते इति भविष्यति। चोरयति चोरयन्ते, पीडयति पीडयन्ते, कारयति कारयन्ते। अत्र पीडयन्ति पीडयन्ते इति भवति। मया दोषः कृतः, पीड्यन्ते इति न भवति, पीडयन्ते। Okay. But Street FR website has Pidyante actually. The FR website shows Pidyante. See, there. See, if you go to the Churadi, the last gana of all the verbs, then you will see this. Chorayati. Wherever there is prerna, wherever you are getting it done, like gachati gamayati, gayati gapayati. Tatra, in all those verbs, it will always remain the same. Pidayati pidayante, chorayati chorayante, karayati karayante, vakarayate. So this will become pidayante. Anil Kumar Mohoday, संशयः अस्ति वा अत्र किमपि? Actually, on the Sanskrit FR website, even for Choryati, it is Choryanti. FR website अस्ति तत्र, for example, तत्र क्षल धातु अस्ति, क्षालयति. Tatra it shows kshalyate, but actually it is kshalyate. So, correct. I mean, I'm not doubting the website, but sometimes there are mistakes there. अस्तु, अग्रे गच्छामः। आरक्षकः सर्वान् गृह्णाति। कस्य क्रमः अस्ति? कृपया अग्रे नयतु झटिति। स्वप्ना महोदय, sorry. Pídyate. Píd is the dhatu plus ya plus te. So then it becomes pídyate, right? Yeah, pídyate. But wherever there is prerna, wherever you are getting the action done, wherever there is prerna, then it will become pidayante. So the last gana, the churadi gana, the last gana of the verbs, there is a prakriya. So that's Pidayati. Pidayan. Nijanta, ni. निजंत इति काचित् संज्ञा अस्ति, निजन्तः। तत्र प्रेरणा अस्ति। फॉर एग्जांपल गायति गापयति गापयति, शृणोति श्रावयति शृणोति शृणोति Shravyati. शृणोति श्रावयति श्रावयति. So this is nijanta, where you are getting it done, or where shishuhu katham shrunoti, mata shishum katham shravayati. Shruyate, matra katha, matra katha shruyate, matra shishum katha shravayate. Shravayate. So it is in this category. पीडयन्ते। महोदय, द्वितीयं वाक्यमपि कथयति इति एव अस्ति, तत्रापि कथयते इति भवति वा? कथयते इति भवति। कथयते, मात्रा शिशुं कथा कथयते।
अस्तु कस्य क्रमः अग्रे अग्रे गच्छामः किञ्चित् आरक्षकः सर्वान् गृह्णाति मोहना शिवकामी मोहना तु न उक्तवती सप्तः अस्ति खलु वदतु महोदय आरक्षकः सर्वान् गृह्णाति महोदय I did not attend last week's class महोदय I'm really चिन्ता नास्ति तर्हि करोतु लट् लकार अस्ति अत्र लुङ् लकार नास्ति आरक्षकेन सर्वान् सर्वः गृह्यते महोदय आरक्षकेन सर्वे गृह्यन्ते आरक्षकेन सर्वे गृह्यन्ते स्वप्न महोदय भवती करोतु शीघ्रं शीघ्रं करोतु गजः धावति गजेन मोहन महोदय तिष्ठतु स्वप्न महोदय भवती करोतु गजेन धाव्यते करोतु अग्रे नर्तकी सभागृहे नृत्यति नर्तक्या सभागृहे नृत्यते उत्तमं कस्य क्रमः सरस्वती महोदय भवती करोतु 17 18 अपि करोतु छात्रः प्रयतते छात्रेण प्रयत्यते उत्तमम् अग्रिमं सः आसन्दे उपविशति तेन आसन्दे उपविश्यते उत्तमम् अग्रे इन्द्र महोदय भवती करोतु वृक्षैः कम्प्यन्ते वृक्षैः कम्प्यते वृक्षैः कम्प्यते अग्रे कः उत्तरं ददाति कः उत्तरं वदति केन उत्तरम् उच्यते केन उत्तरः उच्यते उत्तरं नपुंसकलिङ्गे अस्ति केन उत्तरम् उद्यते खलु उद्यते उच्यते अपि योग्यम् अस्ति तत्र ब्रवति वा वदति वा समानार्थः केन उत्तरम् उच्यते केन सह व्यवहारार्थं किञ्चित् सरलमस्ति उच्यते अतः करोतु केन सह बालकः पाठशालां गच्छति केन सह बालकेन पाठशाला गम्यते अग्रिममपि करोतु महाराजः प्रसादम् अतितिष्ठति महाराजः प्रासादम् अतितिष्ठति महाराजेन प्रासादम् अधिष्ठीयते महाराजेन भवति वा महाराजेण महाराजेन प्रासादं द्वितीय विभक्ति उपयुज्यं कारणे महाराज्ञा राइट महाराज्ञा तृतीय विभक्ति राजन से शब्दः महा होने से अत्र महा अस्ति उपसर्ग अस्ति नाम उपसर्ग नास्ति महा अस्ति खलु महा अस्ति so then it won't become rajnya no it won't become raj it will simply become akaranta pullinga maharajah महाराजेन प्रासादः अधिष्ठीयते उत्तमम् महोदय you say that rule again वदतु सरस्वती महोदय भवती किमपि उक्तवती वा Yeah, can you say that Maha rule? And whenever Maha is coming, it becomes like, Akarant. Atra pashyatu. If you have a sentence like this, Raja prasadam adhitishtati. Tari atra kim bhavati?
राज्ञा राज्ञा प्रासादः अधिष्ठीयते। महाराजः इति नपुंसक क्षम्यतां महाराजः इति अकारान्त पुल्लिंग शब्दः अस्ति। राजा इति नकारान्त पुल्लिंग शब्दः अस्ति। राजा प्रासादम् अधितिष्ठति, राज्ञा प्रासादः अधिष्ठीयते। अग्रे महोदय तिष्ठति अकर्मक धातु वा? तिष्ठति अकर्मक धातु। अतः प्रासादं प्रासादम् इति एव भवति खलु? अधितिष्ठति इत्युक्ते द्वितीयविभक्ति एव उपयुज्यम्। तदेव उक्तवती अहं खलु। महाराजेन प्रासादम् अधिष्ठीयते। महाराजेन प्रासादम् अधिष्ठीयते। प्रासादम् आदि कारणात् अस्ति महोदय, that is not clear whether it is prasadam or prasadah. महोदय विषयद्वयम् अस्ति। प्रथमम् उपपद विभक्ति कर्मणि प्रयोगे न वर्तते वा? उपपद विभक्ति अस्ति चेत् तत्र कर्मणि प्रयोगे तथैव तिष्ठति। सामान्यतः प्रायशः सर्वत्र तथैव तिष्ठति। यथा तवतु धातु अस्ति, तवतु प्रत्यय अस्ति, न तवतु न त्वा प्रत्यय अस्ति वा ल्यप् आदेशः अस्ति, तत्र तथैव तिष्ठति। महाराजः प्रासादं गत्वा अधितिष्ठति, तर्हि तत्र किं भवति? महाराजेन प्रासादं गत्वा अधिष्ठीयते। परञ्च अत्र किञ्चित् सम्भ्रमः अस्ति। प्रासादम् अधितिष्ठति, प्रासादः अधिष्ठीयते। अत्र प्रासादः अधिष्ठीयते इति प्रायशः योग्यः अस्ति। तर्हि अहम् एकवारं दृष्ट्वा तत्र नाम वदिष्यामि। प्रासादम् अधिष्ठीयते सूचयिष्यामि महोदय। मार्गं परितः वृक्षाः सन्ति। कस्य क्रमः अस्ति? अग्रे गच्छामः। अनिल कुमार महोदय। मार्गं परितः वृक्षाः सन्ति। मार्गं परितः वृक्षैः भूयते। भूयते, हाँ। 24 अपि करोतु। आकाशे नक्षत्राणि शोभन्ते। आकाशे नक्षत्राणि शोभ्यन्ते। नक्षत्राणि तत्र तृतीया विभक्ति बहुवचने किं भवति? नक्षत्रभिः नहीं नक्षत्रैः। आकाशे नक्षत्रैः शोभ्यते। शोभ्यते, उत्तमम्। मित्राणि फलरसं सम्पिबति। मित्रैः फलरसं सम्पास्यते। किमर्थं शोभ्यते शोभ्यन्ते नास्ति? हाँ, तत्र नास्ति खलु, कर्मपदमेव नास्ति। आकाशे नक्षत्रैः शोभ्यते। 23 मार्गं परितः मार्गं परितः वृक्षैः भूयते। हाँ, सचिन महोदय भवान् एव करोतु। मित्राणि फलरसं सम्पिबति। मित्रैः फलरसं सम्पास्यते। पास्यते कथम् आगच्छति? पास्यते तु लुट् लकारे खलु। फलरसं पिबति किम् अस्ति चेत् किं भवति अत्र? पीयते। पीयते। पीयते, सम्पीयते। सम्पीयते, हाँ। अग्रिममपि करोतु। महोदय फलरसः पुल्लिंग अकारान्त पुल्लिंग शब्द। हाँ, फलरसं मित्रैः फलरसं सम्पीयते। अकारान्त पुल्लिंग शब्द। सो फलरसः सम्पीयते। रसम् अस्ति खलु, नपुंसकलिङ्गं। द्वयमपि शुद्धं महोदय। फलरसः अपि अस्ति, फलरसम् अपि अस्ति। द्वयमपि शुद्धं। नपुंसक तु अस्ति एव। यदा
यथा महोदय वदति पुल्लिङ्गे अपि अस्ति चेत् फलरसः सम्पीयते। अनिल महोदय अस्ति वा? कापि शङ्का अस्ति? आम् आम् आम्। सचिन महोदय भवान् एव करोतु। सन्यासी अत्र दोषः आसीत्। सन्यासी वृश्चिकम् उपकरोति। सन्यास्या सन्यासिना सन्यासिना वृश्चिकः उपक्रियन्ते। क्रियन्ते न क्रियते। उपक्रियते। वृश्चिकः उपक्रियते। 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 सन्यासिना वृश्चिकः उपक्रियते। करोतु। अग्रे कः अस्ति? बुद्धिमन्तः गुरवः उत्तिष्ठन्ति। 8 अस्ति महोदय। आम्। बुद्धिमन्तः गुरवः उत्तिष्ठन्ति। महोदय उत्तिष्ठन्ति अहं न जानामि। बुद्धिमद्भिः गुरवः उत्तिष्ठन्ति। उत्थीयते। उत्थीयते अस्तु। उत्तीयन्ते। उत्तिष्ठति उत्तिष्ठति वा उत्तिष्ठन्ति। उत्तीयन्ते। उत्थीयन्ते। तिष्ठति किं भवति? स्थीयते भवति खलु? स्थीयति। आम्। अत्र किं भविष्यति? उत्तीयन्ते। Is it correct? So what will it be? Ut adhik sthiyate. Ut sthiyate. किं भवति अस्य रूपम्? एवमेव भवति। बुद्धिमद्भिः न बुद्धिमद्भिः अस्ति। बुद्धिमद्भिः उत्तमम्। बुद्धिमद्भिः गुरवः उत्स्थीयन्ते। गुरुभिः। गुरवः कर्मपदं नास्ति। गुरुभिः। गुरवः। बुद्धिमन्तैः गुरुणा। बुद्धिमद्भिः गुरुभिः उत्स्थीयते। स्थीयते। लक्ष्मी महोदय अवगच्छति वा? आं महोदय, परन्तु अत्र कर्मपदं कर्मपदं नास्ति। उत्तिष्ठन्ति कर्मपदं नास्ति। तर्हि यत्र कुत्रापि कर्मपदं नास्ति तत्र प्रथमपुरुषे एकवचने क्रियापदं भविष्यति। परन्तु तृतीया विभक्ति कस्य तृतीया भवति? कर्मपद कर्ता कर्तृपदस्य तृतीया। कर्तृपदं किं भवति अत्र? गुरवः। गुरवः उत्तिष्ठन्ति। गुरवः इति कर्तृपदमस्ति। तस्य तृतीया किं भवति? गुरुभिः। बुद्धिमन्तः इति कर्तृपदस्य विशेषणमस्ति खलु? विशेषण विशेष्य अनुसारेण नाम नियमेन तत्र विशेषणस्य अपि तृतीया भवति खलु? तर्हि किं भवति? बुद्धिमन्तः बुद्धिमद्भिः गुरुभिः उत्स्थीयते। स्थीयते उत्स्थीयन्ते। करोतु अग्रे। कस्य क्रमः अस्ति? मम क्रमः अस्ति। करोतु। कार्यकर्तृभिः शाटिके क्रियेते। किं भवति? कर्तृभिः। कार्यकर्तृभिः कथम्? कार्यकर्ता। कार्यकर्त्री। कार्यकर्त्र्यः। कार्यकर्तृभिः
कर्तृभिः कार्यकर्तृभिः शाटिके शाटिके क्रियेते क्रियते। अग्रे भवती एव कस्य क्रमः अस्ति अग्रे गीता महोदयात् सा मां शृणोति तया अहं शृणोति श्रूयते श्रूयते श्रूये अहं श्रूये त्वया अहं श्रूये। अग्रे कस्य क्रमः अस्ति? महोदय कार्यकर्त्री ईकारान्त स्त्रीलिंग न तु कार्यकर्त्री अत्र दीर्घ भवति। क्षम्यताम्। कार्यकर्त्र्यः ईकारान्त अहमपि ईकारान्त स्त्रीलिङ्गं क्षम्यताम्। अग्रे कस्य क्रमः अस्ति? मम क्रमः करोतु कृपया। भगिनी भगिनी वार्तां श्रावयति भगिन्या वार्ता श्रव्यते श्रावयते श्रावयते भगिनी भगिन्या वार्ता श्रावयते। बालः अक्षराणि लिखति बालेन अक्षराणि लिख्यन्ते। उत्तमम्। करोतु अग्रे कस्य क्रमः अस्ति? न्यायाधीशः साक्ष्यानि परिशीलयति न्यायाधीशेन साक्ष्यानि परिशील्यन्ते। अग्रे अपि करोतु। गृहस्थः कर्मकरीः प्रेषयति गृहस्थेन कर्मकर्यः प्रेष्यन्ते। उत्तमं प्रेष्यन्ते। कस्य क्रमः अस्ति अग्रे? मम क्रमः विवेकी दुर्व्यसनं त्यजति विवेकिना दुर्व्यसनं त्यज्यते। विवेकिना दुर्व्यसनं त्यज्यते। उत्तमम्। अग्रे अपि करोतु। ग्रन्थकारः प्रगतिं प्राप्नोति ग्रन्थकारेण प्रगतिः प्राप्यते। उत्तमम्। कपिः शाकाः कम्पयति कपिना शाकाः कम्प्यन्ते। उत्तमम्। कम्पयन्ते किं भवति? कपिना कम्पयन्ते शाखाः कम्पयन्ते। अस्तु तर्हि महोदय जस्ट वन लास्ट डाउट चतुर्दश 14th one आरक्षकः सर्वान् गृह्णाति आरक्षकेन सर्वे गृह्ण्यन्ते इति अस्ति वा? व्हाट इज द करेक्ट वन? गृह्यन्ते न भवति वा? गृह्यन्ते इति भवति। अस्तु महोदय धन्यवादः। तर्हि अधुना अग्रे गच्छामः। कर्मणि भूतकाले एतत्तु वयं साक्षात् वस्तुतः पठितवन्तः। महोदय बोध इज निजन्तं वा निजन्तं नास्ति गृह्णाति बोधयति निजन्तम् अस्ति बोधयति बोधयति। ओके सो दैट आल्सो विल बी पितृभिः वयं बोधयते वा बोधयन्ते यत्किमपि कर्मपदम् अस्ति तादृशम्।
Yeah, vayam. So bodhayamahe. बोधयामहे. And preshyati is also nijantam. प्रेष निजन्तं नास्ति, तस्य रूपं प्रेषयति, प्रेषति, प्रेषयति, निजन्तम् अस्ति प्रेष्य. So then it will be preshayante. तर्हि अत्र पश्यतु कर्मणि भूत वदतु. अस्ति वा कापि शङ्का पितामह? परिशीलयति is also nijanta. परिशीलयन्ते. So all the nijantas are tathaiva tishtati except तथैव तिष्ठति. अन्ते एव. अस्तु महोदय, धन्यवादः. अधुना कर्मणि वर्तमाने तु वयं दृष्टवन्तः गम्यते. तस्य कर्मणि भूतकाले किं भवति? अगम्यत. बालकेन पाठशाला गम्यते इति कर्मणि वर्तमान काले भवति. बालकेन पाठशाला गम्यते. कर्मणि भूतकाले कथं भवति? बालकेन पाठशाला अगम्यत. बालकेन पाठशाला अगम्यत. बालकेन भोजनं खाद्यते. वर्तमान काले बालकेन भोजनम् अखाद्यत. पुरुषेण कार्यं क्रियते. पुरुषेण कार्यम् अक्रियत. पुरुषेण कार्याणि क्रियन्ते. पुरुषेण कार्याणि अक्रियन्त. कर्मणि भूतकाले. भूतकाले नाम क्रिया तस्य संपूर्णत्वम् अभवत् इति भूतकाले. अक्रियत. श्रूयते अश्रूयत. क्रियते क्रीणाति. क्रियते अक्रियत अक्रियत. स्मर्यते अस्मर्यत. दृश्यते अदृश्यत. अनन्तरं घ्रायते. बालकः पुष्पं बालकेन पुष्पं घ्रायते. बालकेन पुष्पम् अघ्रायत. कर्तरि प्रयोगे कथं भवति? बालकः पुष्पं जिघ्राति. जिघ्राति. कर्मणि प्रयोगे वर्तमान काले कथं भवति? बालकेन पुष्पं घ्रायते. कर्मणि लङ् लकारे कथं भवति? बालकेन पुष्पम् अघ्रायत. अघ्रायत. दीयते अदीयत. ज्ञायते अज्ञायत. पीयते अपीयत. स्थीयते अस्थीयत. लिख्यते अलिख्यत. कविना कविता लिख्यते. कविना कविता अलिख्यत. अधुना पश्यामः रूपं कथं भवति लङ् लकारे. नाम भूतकाले रूपाणि कथं भवति? प्रथम पुरुषे एकवचने अपठ्यत. द्विवचने अपठ्येताम्. अपठ्यन्त बहुवचने. यदा उत्तम मध्यम पुरुषे कथं भवति? अपठ्यताः अपठ्येताम् अपठ्यध्वम् अपठ्ये अपठ्यावहि अपठ्यामहि. यथा आत्मनेपदस्य आत्मनेपदीनां धातूनां रूपाणि भवन्ति तथैव अत्र अपि दृश्यते. अपठ्यत अपठ्येताम् अपठ्यन्त अपठ्यथाः अपठ्येताम् अपठ्यध्वम्. अत्र पश्यामः रूपाणि कथं भवन्ति. बालकेन पाठः अपठ्यत. अपठ्यत. बालकेन पाठौ अपठ्येताम्. बालकेन पाठाः अपठ्यन्त.
हा? बालकेन बालकेन त्वम् अदृश्यत अदृश्यः बालकः बालकः त्वां पश्यति बालकेन त्वम् बालकः त्वां दृष्टवान् न बालकेन त्वां कथं भवति भूतकाले खलु बालकेन अपश्यसि त्वम् अपश्यसि त्वम् एकनिमिषम् अदृश्यथाः I just wanted to say the first sentence. बालकः त्वां पश्यति इति कर्तरि प्रयोगे अस्ति कर्मणि प्रयोगे किं भवति बालकेन त्वं दृश्यते दृश्यसे अधुना कर्मणि भूतकाले कथं भवति बालकेन त्वम् अदृश्यथाः जयंती महोदय अवगच्छति वा आम् स्पष्टम् आगच्छति स्पष्टं लक्ष्मी महोदय स्पष्टमस्ति वा आं महोदय बालकेन त्वम् अदृश्यथाः अनन्तरं मध्यम पुरुषे द्विवचने बालकेन किं भवति अत्र युवाम् अदृश्येथाम् बालकेन यूयम् अदृश्यध्वम् अदृश्यध्वम् पुनः मध्यम पुरुषे उत्तम पुरुषे किं भवति बालकेन अहम् दृश्ये बालकेन आवाम् अदृश्यावहि दृश्या वही बालकेन वयम् अदृश्यामहि इति भवति खलु स्पष्टमस्ति वा विषयः आं महोदय तर्हि मनसि प्रश्नः उदेति खलु नाम एतानि सर्वाणि रूपाणि किञ्चित् क्लिष्टानि अहं कथं तस्य प्रयोगं करोमि वयम् अपठ्यावहि किमर्थं बालकेन वयम् अदृश्यामहि किञ्चित् काठिन्यम् अस्ति खलु तत्र व्यवहारार्थं काठिन्यम् अस्ति वा नास्ति स्वप्ना महोदय अहं न जानामि न जानाति अस्तु अनिल महोदय काठिन्यम् अस्ति वा नास्ति आम् कठिनं स्वल्प काठिन्यं किञ्चित् काठिन्यं वर्तते उच्चारण तर्हि लोके वयं तत्र शृण्मः वा तादृशं वाक्यानि तादृशानि वाक्यानि वा तादृशं तादृशः प्रयोगः वयं शृण्मः वा बालकेन वयम् अदृश्यामहि क्षम्यताम् एतादृशानि वाक्यानि तु किञ्चित् क्लिष्टानि भवन्ति
तर्हि तस्य नाम अवगमनाय एव अस्ति विषयः। पश्यतु अत्र, तर्हि नाम यत्र कुत्र वा ग्रन्थे यदा उपयोग ग्रन्थे तस्य प्रयोगः, तर्हि तत्र वयम् अवगन्तुं शक्नुमः खलु। व्यवहारे लोके यदा वयं भाषा प्रयुज्यमाना नाम प्रयोगं कुर्मः, तदा तु एतादृशानि रूपाणि तु वयं न प्रयुञ्जामहे खलु। तत्र बहवः विकल्पाः सन्ति, तत्र बहवः विकल्पाः सन्ति भूतकालस्य कृते। तत् अनन्तरं पश्यामः। तर्हि अधुना केवलं तस्य रूपाणि अत्र सम्यक्तया अवगच्छन्तु। अपठ्ये पठ्यावहि एतादृशानि। पुनः अत्र पश्यतु, यदा उपसर्गः अस्ति प्रतिगम्यते, प्रतिगच्छति कर्तरि प्रयोगे, प्रतिगम्यते कर्मणि प्रयोगे। अत्र उपसर्ग किमस्ति? प्रति। प्रति उपसर्ग अस्ति खलु, क्षम्यतां। प्रति अनन्तरं किमस्ति? गम्यते। गम्यते। अत्र लङ्लकारे कथं भवति? प्रति। प्रति अगम्यत। प्रति अगम्यते। प्रति अगम्यते। वस्तुतः लङ्लकार रूपं कस्य भवति? धातोः लङ्लकारं भवति। तर्हि तत्र विसर्गस्य पृथक्करणं भवति। विसर्गं क्षम्यताम्, उपसर्गस्य पृथक्करणं भवति। प्रथमं अत्र पृथक् करोतु उपसर्गः, अनन्तरं धातुः किम् अत्र अस्ति? गम्यते इति अस्ति खलु, तस्य अगम्यते इति भवति। तर्हि रूपं कथं सिद्ध्यति अत्र? प्रति अगम्यते। किमर्थम् अगम्यते? अगम्यत नास्ति? क्षम्यताम्, ऐ एम् सोरि, अगम्यत। प्रति अगम्यत। तर्हि किं भवति अत्र रूपम्? अन्तिमं रूपं किं सिद्ध्यति? प्रतिगम्यत। प्रत्यागम्यत। आगच्छति प्रत्यगम्यत। किमर्थं य आगच्छति इति वयं सर्वं यणसन्धि भवति खलु। इकारात् परम् अकारः अस्ति, यणादेशः भवति। यणादेश इत्युक्ते किं भवति? यकारस्य स्थाने इकारस्य स्थाने यकारः भवति। महोदय, your screen is not visible properly. No, it's visible for me. सम्यक् एव अस्ति। दृश्यते दृश्यते। सम्यक् एव दृश्यते। सम्यक् दृश्यते महोदय। अनिल महोदय, I am not seeing any updates actually. Maybe why don't you go back and come out? द्रष्टुं शक्नुमः। तर्हि इकारस्य स्थाने यकारः इति आदेशः केवलम् इकारस्य स्थाने एव अस्ति। अकारः तत्र एव तिष्ठति। तर्हि अत्र प्रत्य किं भवति अत्र रूपं? प्रत्य त य यक् किं भवति अत्र? प्रत्य गम्य। प्रत्यगम्य। राजश्री महोदय। आं महोदय। अवगच्छति वा? रूपं स्पष्टमस्ति वा? स्पष्टमस्ति। प्रति अत्र सर्वप्रथमं किं करणीयं? उपसर्गः अस्ति, तत्र पृथक् करोतु। प्रतिगम्यते। अत्र अवशिष्टं किमस्ति? धातोः रूपम् अवशिष्टम् अस्ति, गम्यते। तत्र लङ्लकारे रूपं किं सिद्ध्यति? अगम्यत। प्रति अगम्यत। अत्र सन्धिकार्यं कृत्वा प्रत्यगम्यत। प्रत्यगम्यत। अस्तु। बालकः पाठशालातः प्रतिगच्छति। बालकेन पाठशालातः
प्रतिगम्यते, बालकेन पाठशालातः प्रत्यगम्यत, प्रत्यगम्यत लङ्लकारे। महोदय लट् लकारे अपि when the उपसर्ग यदि आगच्छेत् चेत् तथैव तिष्ठति खलु लट् लकारे अधिस्थीयते प्रति अगच्छत्, प्रति अगच्छत्, हाँ कर्तरी प्रयोगे। इति भवति खलु। बालकः पाठशालातः प्रतिगच्छति, बालकः पाठशालातः प्रत्यगच्छत्। मोहना महोदय स्पष्टमस्ति वा? मोहना महोदय अस्ति वा कक्षायाम्? अन्ये कार्ये व्यस्ता अस्ति खलु। सचिन महोदय स्पष्टमस्ति वा? आम् महोदय स्पष्टमस्ति। स्पष्टमस्ति। अनन्तरं जयन्ती महोदय? आं महोदय स्पष्टमस्ति। अखिला महोदय? एक सूचनं, the rules are constant, only the right rules are constant. अस्तु। अखिला महोदय? स्पष्टमस्ति महोदय, किन्तु स्मरणे कथं करणीयम् इति एव किं कथं करणीयं? प्रयोगसमये वयं बहु योजनां कृत्वा प्रयोगसमये तु किञ्चित् काठिन्यं वर्तते, तस्य कृते अभ्यासः आवश्यकः, नाम सम्भाषणस्य अभ्यासः आवश्यकः। अत्र कानिचन There is a message from Madhumati Mahodaya. किमस्ति? Can you please repeat? पुरातन मेसेज महोदय, प्राचीन सन्देशः। एवं वा? किं रिपीट्, किं पुनः किं वदामि? मधुमती महोदय, यदा किञ्चित् काठिन्यम् अस्ति, यदा तत्र ध्वनेः काठिन्यम् अस्ति चेत् पुनः एकवारं चैट् मध्ये सन्देशं स्थापयतु। नाम किं पुनः वदामि? लङ्लकारे वा किं, कुत्र अस्ति काठिन्यं? चैट बॉक्स मध्ये लिखतु पुनः एकवारम्, अहं पुनः एकवारं वदिष्यामि। लङ्लकारः अत्र भवतु, लङ्लकारस्य पुनः महोदय, कर्तरी प्रयोगे अपि वयं भूतकालप्रयोजनं न कुर्वन्ति। तस्य कृते तवतु प्रत्ययः अस्ति, तवतु प्रयति एव प्रयोगम् अधिकं भवति। So this is even more rare to use. This is even more rare to use. Very true. But we have to know this. But it is important to know these forms, because you may find them in Bhagavad Gita, or you may find them in Ramayanam, or anything that you want to pursue further. If you want to pursue Shastras, it is very common to see this. It is not uncommon to see this, so to say. So we should know that. कर्मणि प्रयोगे तु त प्रत्ययः एव, त प्रत्ययः तत्र भाषणे तु त प्रत्ययः। त प्रत्ययः वस्तुतः अद्य एव अहं पाठयितुम् इच्छामि, परञ्च अधुना समयाभावात् न शक्यते। मधुमती महोदय किञ्चित् अत्र अवधानं ददातु। अत्र किम् अस्ति? अत्र रूपाणि कर्मणि वर्तमाने, कर्मणि वर्तमाने तु भवती प्रायशः जानाति। गम्यते, खाद्यते, क्रियते, तस्य कर्मणि भूतकाले रूपाणि कथं भवति? अगम्यत। तत्र पूर्णतकारः अस्ति, नाम हलन्तः नास्ति। अगम्यत, अखाद्यत, अक्रियत, अश्रूयत। पश्यतु,
श्रूयते अश्रूयत। अधुना कर्तरी प्रयोगे कथं भवति? श्रोता गीतं शृणोति। कर्तरी प्रयोगे लङ्लकारे कथं भवति? श्रोता गीतं अश्रूयत् वा श्रुतवान्। कर्मणि प्रयोगे वर्तमान काले कथं भवति? श्रोत्रा गीतं श्रूयते वर्तमान काले। कर्मणि भूतकाले कथं भवति? श्रोत्रा गीतं अश्रूयत अश्रूयत अक्रियत अस्मर्यत अदृश्यत। एतादृशानि रूपाणि सन्ति। अनन्तरम् अत्र पश्यतु अपठ्यथ अपठ्यताम् अपठ्यन्त अपठ्यथाः अपठ्यथाम् अपठ्यध्वम् अपठ्ये अपठ्यावहि अपठ्यामहि। अत्र कानिचन वाक्यानि दर्शितानि सन्ति। अत्र पश्यतु बालकेन पाठः अपठ्यत क्षम्यताम् पाठौ अपठ्यताम् पाठाः अपठ्यन्तः अपठ्यन्त। अनन्तरं भिन्नं वाक्यमस्ति बालकः त्वां पश्यति। कर्तरी प्रयोगे अस्ति बालकेन त्वं दृश्यसे। कर्मणि प्रयोगे लट् लकारे। कर्मणि प्रयोगे लङ्लकारे कथं भवति? बालकेन त्वम् अदृश्यथाः युवाम् अदृश्येथाम् अदृश्यध्वम् अहम् अदृश्ये आवाम् अदृश्यावहि वयम् अदृश्यामहि। अनन्तरम् अत्र विषयकः अस्ति यदा उपसर्गः अस्ति चेत् रूपं कथं सिद्ध्यति इति प्रश्नः। तर्हि तत्र क्रिया कथं वर्तते? प्रथम उपसर्गं पृथक् करोतु। अनन्तरं क्रियायाः पुरतः किं अकारः योजयतु। तर्हि किं भवति? प्रतिगम्यते इति रूपमस्ति। प्रतिगम्यते प्रति अगम्यत इति रूपं सिद्ध्यति। अत्र सन्धिकार्यं वर्तते। सन्धिकार्यं कृत्वा रूपं किं सिद्ध्यति? प्रत्यगम्यत प्रत्यगम्यत। अग्रे अत्र काश्चन धातवः सन्ति। अत्र पश्यतु आगम्यते। अत्र रूपं कथं भवति? लङ्लकारे वदतु कस्य क्रमः अस्ति अधुना? स्वप्ना महोदय भवती आरम्भं करोतु। आगम्यत अत्र रूपं किं सिद्ध्यति? आगम्यत आगम्यत। अग्रे कस्य क्रमः अस्ति? उत्स्थीयते। सरस्वती उत् लङ्लकारे किं भवति? उत्स्थीयते। अ प्लस स्थीयते स्थीयत। किं भवति अत्र रूपम्? उत उत स्थीयते उत उत्स्थीयत। तकार योग अकार था। हाँ सॉरी स्थीयत। उत्स्थीयत। हाँ कस्य क्रमः अस्ति? अवगम्यते। एकनिमिष इंदिरा महोदय भवती करोतु। अवगम्यते। अव अधिक अगम्यत अवागम्यत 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 अवागम्यत। उत्तमं। हाँ जयन्ती महोदय भवती करोतु। परिशील्यते। परि प्लस आ प्लस शील्यते। परि प्लस आ प्लस शील्यते। परिशील्यते परिशील्यते। E plus A becomes
ए इ परिशील्यते वो पर्य महोदय जनसन्धि भव्यते जनसन्धि राममूर्ति महोदय भवान् करोतु निर्दिश्यते निर्दिश्यते उपसर्ग किमस्ति निर्यदर्श्यत अदर्श्यत इति रूपमस्ति अत्र अदिश्यते संलकारं किमस्ति अदर्श्यत आ प्लस दी अदिश्यते अदृश्यत that is correct yeah yeah a plus a so niradishyat निरदिश्यते a plus a becomes a महोदय परन्तु आ परे निर आकारान्त आ स्वरसन्धि अस्ति वा निराश्यते इर्नु करनाल கிடையாது ओ निर ओके ओके निर अस्तु अस्तु निर्दिश्यते ओके there is no other कस्य क्रमः अग्रे पंचमः विस्मर्यते विस्मर्यते वि प्लस स्मर्यते वि प्लस स्मर्यते वि प्लस अस्मर्यत स्मर्यत व्यस्मर्यत व्यस्मर्यत आदिश्यते अत्र कस्य क्रमः अस्ति अग्रे मम क्रमः अस्ति वदतु आ प्लस दिश्यते आ प्लस अदिश्यत अदिश्यत आदिश्यत आदिश्यत उत्तमम् अत्र मम करोतु प्राप्यते प्राप्यते महोदय अ प्लस आ प्राप्यते दीर्घसन्धि प्राप्यते सन्धि भवति महोदय अवगच्छति वा मोहन महोदय प्राप्यत आं महोदय संगृह्णाति अवगच्छति संगृह्यते संगृह्यते कस्य क्रमः अस्ति अग्रे अष्टः नंबर 8 करोतु लक्ष्मी महोदय संगृह्यते गृह्यते अगृह्यत सं प्लस अगृह्यते समागृह्यत उत्तमं समागृह्यत अग्रे विक्षिप्यते वि प्लस क्षिप्यते अक्षिप्यत बी प्लस अक्षिप्यत वेक्षिप्यत वेक्षिप्यत
किं भवति? व्यक्षिप्यत। अभिनिन्द्यते अभिनिन्द्यते। अभि अधिकं निन्द्यते अनिन्द्यत अभ्यनिन्द्यत। उत्तमम्। अभ्यनिन्द्यत। उत्तमम्। अभ्यनिन्द्यत। अभिनिन्द्यते तस्य कर्मणि रूपे कर्तरि प्रयोगे किं रूपं भवति? निन्दति निन्दति। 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 अभिनिन्दति। अभिनिन्दति। महोदय पुनः एकवारं वदतु। अभिनिन्दते किं भवति? अभिनिन्द्यते अनन्तरम् उपसर्ग पृथक् करोतु। अभि अधिक निन्द्यते लङ् लकारे अभि अनिन्द्यत। अभि तत्र इकार अकार तत्र यकारः भवति। अभ्य अभ्यनिन्द्यत। अभि अस्तु। अवगच्छति? आं महोदय। अस्तु। मम महोदय कृपया संगृह्यते how we got some महोदय कथं? Some is actually this is the upasarga. Some. मकारः अस्ति तत्र some. समागच्छति। संगच्छति संगृह्णते। अभ्यानन्द प्रक्षाल्यते कस्य क्रमः अस्ति अग्रे? मया करणीयं। प्र प्लस अक्षाल्यते प्र प्लस अक्षाल्यत प्राक्षाल्यत। प्राक्षाल्यत। उत्तमं। प्राक्षाल्यत। एकं वाक्यं करोतु अखिल महोदय। प्राक्षाल्यत। अन्म्यूट् कृत्वा करोतु। बालकेन वस्त्रम् अप्राक्षाल्यत। उत्तमं। बालकेन वस्त्रम् अप्राक्षाल्यत। अप्राक्षाल्यत। क्षम्यताम्। अस्तु तर्हि एतादृशानि सन्ति सर्वम्। अत्र व्यवहारे तस्य पर्यायः कः? कर्मणि प्रयोगे एकनिमिषम्। तर्हि कर्मणि प्रयोगे भूतकाले तस्य पर्यायः किम् अस्ति? पर्यायः कः अस्ति? क्षम्यताम्। तर्हि क प्रत्ययः अस्ति। नाम बालकेन पाठः अपठ्यत बालकेन पाठः पठितः। पाठः पठितः। बालकेन कविता पठिता बालकेन पुस्तकं पठितं। तस्य पर्यायवाचक अस्ति अत्र। नाम व्यवहारे तथैव तस्य प्रयोगं भवति। किञ्चित् स्पृशामः। त प्रत्ययः अस्ति। 5 निमिषाः अवशिष्टाः सन्ति। अधुना बालकः पाठं पठति। बालकः पाठं पठितवान्। कर्तरि लङ् लकारे बालकः पाठं पठितवान्। कर्मणि किं भवति? बालकेन पाठः अपठ्यत। अत्र किञ्चित् काठिन्यं वर्तते खलु। अपठ्यत अपठ्येताम्। तस्य एकः विकल्पः अस्ति अस्माकं समीपे। त प्रत्ययः इति अस्ति। प्रत्ययः प्रत्ययः। प्रत्ययः इत्युक्ते किम्? सफिक्स। सफिक्स। प्रत्ययः इत्युक्ते सफिक्स। नाम संस्कृते वस्तुतः मूलतः शब्दाः द्विविधाः। एते भेदद्वयमस्ति शब्द संस्कृते। तौ तौ क्रियापदं नामपदं। नामपदं क्रियापदं।
यत्र कुत्रापि वा भवतु, नामपदं वा भवतु, क्रियापदं वा भवतु, तत्र प्रत्ययः तु आगच्छति एव खलु। बालकः पाठं पठति, अत्र बालकः कर्ता अस्ति। बालकस्य प्रातिपदिकं किमस्ति? बालक। बालक। परञ्च अत्र किं श्रूयते? बालकः। बालकः कथं सिद्ध्यति? तत्र काचित् प्रक्रिया भवति। प्रथमा विभक्तौ एकवचने बालकः प्रातिपदिकमस्ति, तस्य प्रक्रियायाः अनन्तरं बालकः इति रूपं सिद्ध्यति। अवगच्छति वा? बालकः। So there is a process of pratyayah and we arrive at balakah. तथैव पाठं। पाठः इति प्रातिपदिकम् अस्ति, तत्र द्वितीया विभक्तौ एकवचने किं रूपं भवति? पाठं। पाठं। बालकः पाठम्। अनन्तरं पठति। धातु कः अस्ति अत्र? पठ धातु। किं श्रूयते? पठति। अति कुतः आगच्छति? तिङन्त नाम तत्र प्रक्रिया अस्ति। तिङन्त प्रक्रिया, तत्र पठति प्रथमा विभक्तौ एकवचने पठति इति रूपं सिद्ध्यति। अतः बालकः पाठं पठति। तर्हि सर्वत्र प्रत्ययः तु योजनीयः एव। अतः प्रत्ययः अनन्तरं तत्र भिन्ना भिन्ना नाम बहवः प्रत्ययाः सन्ति अस्माकं व्याकरणे। यथा कृदन्त प्रत्ययः, तद्धित प्रत्ययाः, नैकाः प्रत्ययाः सन्ति। तेषु क्त प्रत्ययः कृत् प्रत्यये अन्तर्भूतः अस्ति। कृत् प्रत्ययः इति तस्य शताधिकाः प्रत्ययाः सन्ति कृत् प्रत्यये। तेषु क्त्वा प्रत्ययः, तवतु प्रत्ययः, ल्यब् आदेशः, एते सर्वे कृत् प्रत्यये अन्तर्भूताः सन्ति। तेषु अन्यतम नाम तेषु एकः प्रत्ययः अस्ति क्त प्रत्ययः। क्त प्रत्ययः अत्र पश्यतु। क्त प्रत्यय तत्र योजयित्वा वयं किं रूपम् अत्र सिद्ध्यति? पठितवान् अस्ति खलु? पठितवान्। तर्हि अत्र वान् इति त्यजतु। तवतु प्रत्यय अस्ति अत्र वान् इति त्यजतु। अत्र रूपं किं सिद्ध्यति? पठित। पठितः कर्मणि प्रयोगे, एतदस्ति कर्तरि प्रयोगे, कर्मणि प्रयोगे पठितः। पठिता, पठितं, पठितं। बालकेन पाठः पठितः। बालकेन पाठः अपठ्यत, बालकेन पाठः पठितः। समानार्थी वाक्य नाम वाक्यद्वयं समानार्थी। बालकेन पाठः पठितः। परञ्च अत्र यथा कर्मपदस्य महोदय एक प्रश्नः अस्ति। बालकः पाठं पठितवान्, अत्र पठितवान् अस्ति। पठितवान् इस् पास्ट टेन्स्। I am just showing you the rule. लङ् लकारः। पठितः इत्युक्ते किस् लकारः? विच् लकारः? पठितः कर्मणि प्रयोगे अस्ति महोदय। कर्मणि प्रयोगे बालकेन पाठः अपठ्यत। अपठ्यत। तत्र अपठ्यत इति किञ्चित् काठिन्यम् अस्ति खलु? अपठ्यत, अपठ्यन्त। तर्हि तस्य विकल्पः किम् अस्ति तस्य कृते? क्त प्रत्ययः अस्ति। क्त प्रत्यय इत्युक्ते कथं तस्य रूपं कथं सिद्ध्यति? तवतु प्रत्ययः अस्ति खलु? पठितवान्। वान् इति निष्कासयतु। अवशिष्टं किमस्ति? पठितः, पठितः, पठिता, पठितं। नाम यथा so I am getting for karmani prayogah. Instead of apathyata, I can say patitah. I can say patitah. महोदय ये कर्मणि प्रयोगः अस्ति वा? कर्मणि प्रयोगे. So but this is
नाम लिंगानुसारं प्रचलति। यथा पाठः पाठः पठितः पाठः पठितः, कविता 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 पठिता, पुस्तकं पुस्तकं पठितं पुस्तकं पठितम्। So now we have an option to say in Karmani Bhutkal, instead of saying apatyata, we can say patitah. There again we have to see the lingam. Patah patitah, kavita patita, stotram patitam, pustakam patitam. इति अस्माकं समीपे विकल्पः अस्ति। महोदय क्ता प्रत्ययस्य अपि नवरूपाणि भवन्ति। आमां तत् वस्तुतः 21 रूपाणि खलु? नव न 21 सप्तविभक्तयः। क्रियापदं नास्ति। क्रियापदं नास्ति, क्रियापदं नामपदं नामपदमेव अस्ति। विभक्ति वस्तुतः तत्र प्रत्येकस्मिन् वाक्ये क्रियापदं भवति एव। यदा क्रियापदं न श्रूयते चेत् किं भवति, तत्र अन्तर्भूतः भवति। अस् धातु अस्ति वा भू धातु अस्ति। बालकः पाठं पठितवान् इति वाक्यं वस्तुतः अपूर्णं वाक्यम् अस्ति खलु। बालकः पाठं पठितवान् अस्ति, बालकः पाठं पठितवान् आसीत्, यत्किमपि खलु। अस्ति आसीत् इति वयं व्यवहारे वदामः। तथैव कर्मणि प्रयोगे अपि बालकेन पाठः पठितः अस्ति, बालकेन पाठः पठितः आसीत्, तथैव भवति। सो पठितः वस्तुतः क्रियापदं नास्ति, क्रियापदं नास्ति, तत्र क्रियापदम् अन्तर्भूतः अस्ति, नाम अस्ति वा भवति वा यत्किमपि। बालकेन पाठः बालकेन पाठाः पठिताः, बालकेन पाठाः पठिताः, तथैव भवति। बालकेन कविता पठिता, बालकेन कविताः पठिताः। बालकेन स्तोत्रं पठितं, बालकेन स्तोत्राणि पठितानि। शिक्षकेन वाक्यानि उक्तानि, शिक्षकेन वाक्यम् उक्तं, शिक्षकेन वाक्यानि उक्तानि। शिक्षकेन वाक्यं दर्शितं, शिक्षकेन वाक्यानि दर्शितानि। So now I have options. I can say शिक्षकेन वाक्यं अदृश्यत, शिक्षकेन वाक्यं अदृश्यत, or I can use शिक्षकेन वाक्यं दर्शितम्। अदृश्यत न दर्शितं न, अदर्शित अदर्शित किं दर्शितः अदर्शित, शिक्षकेन वाक्यं दर्शितम्। सो अधुना समयः तु जातः। अत्र किञ्चित् स्पृशामः। अग्रिमे पाठे त प्रत्यय किञ्चित् नाम तत्र तस्य अभ्यासः वयं करिष्यामः। त प्रत्ययः तत्र बहु उपयोगी प्रत्ययः अस्ति अस्माकं व्यवहारे। तस्य उपयोगः बहवः तत्र सर्वत्र दृश्यते। पठितः, खादितः, श्रुतः, वाक्य मया श्लोकं श्रुतं, मया पाठः श्रुतः, तादृशानि वाक्यानि बहूनि सन्ति। तर्हि यावत्पर्यन्त किमपि कोऽपि प्रश्नः अस्ति चेत् पृच्छतु। अधुना 8:00 तु जातः, समापयामः। तस्मात् पूर्वं प्रश्नः अस्ति चेत् पृच्छतु। राजश्री महोदय, स्पष्टमस्ति वा विषयः? आं महोदय।
अस्ति महोदय, परन्तु अग्रिम सप्ताहे पुनरपि त प्रत्ययस्य अभ्यासं तु वयं करिष्यामः एव। धन्यवादः। सरस्वती महोदय स्पष्टमस्ति। इंदिरा महोदय? आं महोदय। सचिन महोदय? आं महोदय स्पष्ट। विषयः अवगतः वा? अवगतम्। अवगतम्। अवगतं महोदय। यत्र तत्र यदा कर्मपदं नास्ति तर्हि अवगतम्। विषयः अवगतः, विषयः अवगतः। तत्र किमपि नास्ति चेत् अवगतं वा नाम अवगतं, सामान्यतः अवगतम्। आम् अवगतं। तथैव अस्ति। अस्तु, तर्हि समापयामः। एकः संशयः अस्ति महोदय। पृच्छतु कृपया। कर्मणि प्रयोगे लट्लकारे भवान् उक्तवान् खलु निजन्तरूपम् एव तत्र बोधयति इति अस्ति चेत् बोधया बोधयते तादृशं, तो तत् चुरादिगणः। परन्तु दिवादिगणे अपि य अस्ति प्रत्ययः, तत् विकरणम् अस्ति महोदय। अत्र गणकार्यं मध्ये निजन्त अस्ति, अनन्तरं शप् प्रत्ययः अस्ति खलु, अतः तत्र भेदः अस्ति। अस्तु, परन्तु अन्तिमरूपं तु समानमेव खलु? समानमेव दृश्यते, तत्र प्रक्रिया भिन्ना अस्ति। अस्तु, तो प्रथमं धातोः घन ज्ञानम् आवश्यकं वा? किञ्चित् आवश्यकम्। अस्तु, आवश्यकं नाम प्राथमिकतया आवश्यकं नास्ति, परञ्च यदा पठामः चेत् आवश्यकम् अस्ति। धन्यवादः Mahodaya. Where can we verify what we have written is correct? So if that the Sanskrit.fr with the Sanskrit grammarian website, if it is wrong, then no, it is not wrong. It is no, I'm not saying it is wrong, but we have to recheck that. That's all I'm saying. So if that's what I'm saying. But for 10th Gana, it is not correct, this Karmani thing. All are incorrect actually. Yeah, it is incorrect. So is there any other find out? Because that day you asked me about Kshala, yeah, Kshala and Kshala. So that's what I realized when I saw the website. So everywhere it is doing Kshalyate, Kshalyate. It is actually Kshala. Yeah. So where do we refer? Because we don't know what is right, which Gana it goes. Yes, at the beginning level. No, online I think there is, I don't know if there is any. I didn't find anything which has Karmani. The FR website was at least one where something was mentioned. Yes, correct. Otherwise, there is no website with that. Mahadaya, we rely what you are teaching. We don't check other things. Sir, I will do my best. Guru vina jnanam na. I will do my best. Please be assured. Yes. But I will do my best. Yes. Karmani is very tough. Yes, I agree. Passive, who talks even in English, so. No, we are already doing. We are Shruyate va, Avagatam va. It's all Karmani only. We don't realize that. Shruyate va, Avagatam va. I think in Sanskrit, Karmani is very natural. It will. It's very beautiful too. Sanskritam. Drishyate va. Mama phalakam atra sanganakasya phalakam drishyate va. It is Karmani. Bhavatbihi drishyate va. Is it being seen by all of you? Bhavatbihi drishyate va. But we don't say Bhavatbihi. That's why we don't realize. Drishyate va, Shruyate va. Bhavatbihi maya mama dhvani Shruyate va. So it's all Karmani only. So we don't realize that. So, but Karmani is very widely used. And we have to have Karmani in our arsenal, right? We can't always be speaking in Kartari. So for that Lalityam or Vaividhyam or all of that, we need Karmani. Yeah? So in our arsenal, we need that Bana, Karmani. So that has to be used. So it's important to know all this. How is the Kridanta Rupa Nandini book? Kridanta Rupa Nandini. We can use that as a reference. Yeah, we can use that as a reference. Sanskrit Bharat, Jagannath Hegde Mahodaya, Pagan, Sa Namate,
Yeah, so he has authored that book, Krudanta Rupanandini. Krudanta Rupanandini. So, but for initial thing, we can always rely on Pathitavan and then derive the Rupa, you know. So, for the first 40, 50 verbs that we know, we can derive that. That is only when, you know, we have to do a little higher or where there is very sukshma bhed, then we will have to refer to Krudanta Rupanandini. But till that time, we can do all of this. That is fine. अस्तु महोदय. Yeah. अस्तु तर्हि समापयामः शान्तिमन्त्रेण. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ओम शांति शांति शांति. हरि ओम. अस्तु तर्हि पुनर्मिलामः. धन्यवादः सर्वेभ्यः. धन्यवादः. धन्यवादः महोदय. शुभरात्रिः. धन्यवादः महोदय. धन्यवादः महोदय. धन्यवादः. धन्यवादः.